नमस्ते सदा वत्सले मातृभूमे नमस्ते सदा वत्सले मातृभूमे तुया हिन्दुभूमे सुखं वर्धितोऽहम् हिन्दुभूमे सुखं वर्धितोऽहम् महामङ्गले पुण्यभूमे त्वदर्थे पुण्यभूमे त्वदर्थे वदत्वेषकायो नमस्ते नमस्ते तत्त्वेषकायो नमस्ते नमस्ते प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता शक्तिमन् हिन्दुराष्ट्राङ्गभूता मे सादरं त्वां नमामो वयम् सादरं त्वां नमामो वयम् तुधियाय कार्याय बद्धा कटीयम् कार्याय बद्धा कटीयम् शुभामाशिषं देहि तत्पूर्तये आशिषं देहि तत्पूर्तये अजय्याञ्च विश्वस्य देहि सशक्तिम् ध्येयाञ्च विश्वस्य देहि शक्तिम् शीलं जगद्येन नम्रं भवेत् शीलं जगद्येन नम्रं भवेत् सुतं चैव यत्कण्ठकाकीर्णमार्गम् सुतञ्चैव यत्कण्डकाकीर्णमार्गम् स्वयं स्वीकृतं न सुखं कारये स्वयं स्वीकृतं न सुखं कारये समुत्कर्ष निःश्रेयसस्यैकमुग्रम् समुत्कर्षनिःश्रेयसस्यैकमुग्रम् परं साधनं नाम वीरव्रतम् परं साधनं नाम वीरप्रदम् मदन्तस्फुरत्वक्षया ध्येयनिष्ठा स्फुरत्वक्षया ध्येयनिष्ठा नन्दः प्रजागर्तु तीव्रानिशम् प्रजागतुतीवानिशम् क्षेत्री च न संहदा कार्यशक्ति यत्री च संहता कार्यशक्ति आयास्य धर्मस्य संरक्षणम् आयस्य धर्मस्य संरक्षणम् परं वैभवं नेतुमेतत्स्वराष्ट्रम् परं वैभवन्येतुमेतत् स्वराष्ट्रम् समर्था भवत्वाशिषादेवृशम् समर्था भवत्वाचिशातीर्षम् भारत माता की जय। भारत माता की जय।